तिरोहति एतावान् च यान् च पौरुषः पादौ च विश्वभूतानि त्रिपादस्यामृतं देवे त्रिपादोर्धव उदयत्पौरुषः पादौ सेह भवत्पुनः ततो विश्वं विक्रामशासनान् ततो विराट जायत विराजो वधिपौरुषः स जातो वद्धरिचत पश्चात् भूमिमथो पुरः तस्मात् ज्ञाः सर्वभूतः संवृतं मृगदाज्यं पशुस्ताञ्चक्रे वायव्यानारण्याग्राम्याश्च तस्मात् ज्ञाः सर्वभूतः सामानि जगिरे छन्दागुंसि जगिरे तस्मात् जजु तस्मात् अजायत तस्मात् जायन्त एके चोभयागतः गावो हजगिरे तस्मात् जाता अजावयः कं जज्ञं बलिर्षिप्रोक्तं पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकर्षये जत्पुरुषं जदधो कथिता च कल्पयन्यामुखं किमस्यासेत् किं बाहो किमोरो पादामुच्येते ब्रह्मणोच्च मुखमासेत् बाहो राजन्यः कृताः ओरो ददशुद्वैत्सः पुत्रं शूद्रो वजायत चन्द्रमा मनसो जातचक्षुः सूर्यो वजायत श्रोत्रात्माजुश्च प्राणश्च मुखादग्निरजायत नाभ्यायासेदन्तरिक्षगुंसेस्नोर्ध्योः समवर्तत बुद्ध्यम्भो मृतिकः श्रोत्रान् तथा लोकामकल्पयन् यत्पुरुषेण हविषा देवा जज्ञवता पसन्तोश्चासीदाज्यं गृह्मयिद्मः सरधविः सप्तास्यासन् परिधैस्त्रिः सप्तसमिधः कृताः देवा जगद्धन्मानाम् अवधनं पुरुषं पशुं जज्ञेन जगमय देवास्तानि धर्माणि प्रथमान्यासन्नते हनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति